नमो समीरग्रीवासहस्राक्षाय मीडुषे अथो येऽस्य सत्त्वामहन्तेभ्यो नमः प्रमुञ्चतन्मनस्मभरात्रियोज्ञां यास्ते हस्तैश्वपराता भगवोभव अवतत्यनुस्त्वं सहस्राक्षुषते सुरे निशीर्य शल्यानां मुखाशिवो न सुमनाभव विद्यन्तनः कपर्जनो विषयोपाणुनामुद अनेशन्नस्यैश्वरावरस्सनि सङ्गतिः या ते हेति मेढुस्तमस्ते बभूवते धनुः तयास्मां विश्वतः त्रयक्ष्मया परिभुजा नमस्ते अस्त्वायुधायानाथराय कृष्णवे उभाभ्यां दते नमो आप्रान्तवदन्वने परिते तन्नमहेति अस्मान् विश्वतः अथो यशतिस्तवारे अस्मन्निदेहितम् नमस्ते अस्तु भगवान् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय प्रत्यञ्जय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनान्ये दिशाञ्जपते नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पते नमो नमः सस्मिञ्जराय द्विषीमते पतीनां पते नमो नमो बभ्रुषाय विद्यादिनां पते नमो नमो हरिकेशायोपवीतिने पुष्टानां पते नमो नमो भवस्य हेत्यैयतां पते नमो नमो रुद्राय तथामिने क्षेत्राणां पते नमो नमः सूताय हत्याय वनानां पते नमो नमो रोहिताय स्तपते वृक्षाणां पते नमो नमो मन्त्रिणे अमरणीयाय पक्षाणां पते नमो नमो भुवन्ते वागस्पताय कुशलीनां पते नमो नमः उच्चैर्घोषाय स्कन्देते पत्रीणां पते नमो नमः कृष्णवीताय धावते सत्मनां पते नमः नमः सहमानानि व्याधिनां पते नमो नमः कपुलानि शङ्किनेस्तेनां पते नमो नमो निशङ्किनि श्रीमते दस्तानां पते नमो नमो वञ्च्यते विवञ्च्यते स्थायूनां पते नमो नमो निकेतवे कलिकलायारण्यानां पते नमो नमः श्रुताविभ्यो निकालंसभ्यो मुष्णानां पते नमो नमः सिमभ्यो नक्तञ्चरभ्यः प्रदत्तानां पते नमो नमः पुष्णेशनेगिरिजलाभ्य प्रत्यानां पते नमो नमः शुमद्भ्यो तन्वाभिभ्यस्तवो नमो नमः आनन्वान्येभ्यः प्रतिदानेभ्यस्तवो नमो नमः आयच्छद्भ्यो विसृजद्भ्यस्तवो नमो नमो अस्यद्भ्यो विद्यद्भ्यस्तवो नमो नमः आसीनेभ्यः शयानेभ्यस्तवो नमो नमः सुपद्भ्यो जाग्रद्भ्यस्तवो नमो नमः स्त्रीस्तद्भ्यो धावद्भ्यस्तवो नमो नमः सभाभ्यः सभापतिभ्यस्तवो नमो नमः अश्वेभ्यो अश्वपतिभ्यस्तवो नमः नमः व्याधिनेभ्यो विविध्यन्तेभ्यस्तवो नमो नमः गुणाभ्यस्तुगमतेभ्यस्तवो नमो नमः वृषेभ्यो वृषपतिभ्यस्तवो नमो नमः व्रातेभ्यो व्रातपतिभ्यस्तवो नमो नमो गणेभ्यो गणपतिभ्यस्तवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यस्तवो नमो नमः महद्भ्यः सुकृतेभ्यस्तवो नमो नमो रथेभ्यो रथेभ्यस्तवो नमो